तर्हि वर्षं गतः इति वर्षः इति रूपम् अभवत्। तदनन्तरम् अग्रे गच्छामः अग्रिमं सूत्रं किमस्ति अग्रिमं सूत्रं पदम् अस्मिन् दृश्यम् इति। पदम् अस्मिन् दृश्यम् इत्यर्थे किं भवति पदम् अस्मिन् दृश्ये इति त्रिपदं सूत्रं पद्यः इति उदाहरणमस्ति। पदम् अस्मिन् दृश्ये इति सप्तम्यर्थ तत्र किमस्ति दृश्यसमानाधिकरण दृश्यसमाना प्रथमान्तात् पदशब्दात् दृश्यम् इत्यर्थे यत् इत्यर्थः। किञ्चित् विचित्रार्थः अस्ति वदामि। प्रथमान्तात् पदशब्दात् दृश्यते इत्यर्थे यद् इत्यर्थः। यदा यत्र यत्र भवन्तः गच्छन्ति क्षेत्रे वा कुत्रचित् तत्र किञ्चित् एवं भवति किं वदति तत्र पङ्कः अस्ति इति चिन्तयतु जलयुक्तं। यदि तत्र पादं स्थापयति चेत् पादस्य मार्किङ्ग् तत्र दृश्यते। यत्र आर्द्रं भवति यत्र आर्द्रं स्थानं भवति तत्र पदं स्थापयति पादं स्थापयति चेत् तत्र किं भवति तत्र पादस्य चिह्नं तत्र दृश्यते पादचिह्नं तत्र दृश्यते। तदेव तत्र वदति पादं तदेव तत्र तस्य अर्थः पदम् अस्मिन् दृश्यम् इत्यर्थे पाद्यः इति शब्दः भवति पाद्यः इति शब्दः पद्यः इति शब्दः भवति पद्यः। पद्यः इत्युक्ते कः अर्थः कीचट् पद्यः इत्युक्ते कीचट्। किमर्थं पद्यः इत्युच्यते तस्य तत्र पादं स्थापयति चेत् पादस्य चिह्नं तत्र दृश्यते तेन कारणेन तस्य पद्य इति शब्दः पद्य। तदेव पदम् अस्मिन् दृश्यते प्रथमान्तात् पदशब्दात् दृश्यम् इत्यर्थे यत् स्यात् इत्यर्थः यत् इत्यर्थः। तर्हि अत्र तत्र किं भवति पदशब्दः पद तत्र विग्रहवाक्यं किं भवति पद्यः कर्दमः पद्यः कर्दमः पद्यमः कर्दमः इत्युक्ते किचट् कर्दमः इत्युक्ते किचट् कर्दमः इति शब्दः अस्ति खलु। तत्र न अतिशुष्कः इत्यर्थः कीदृशः कर्दमः अतिशुष्कः नास्ति किञ्चित् आर्द्रमस्ति तेन कारणेन तत्र पदं स्थापयति चेत् तत्र पदचिह्नं तत्र दृश्येत। तदेव न अतिशुष्क इत्यर्थः अतिशुष्कं नास्ति इति पद्यः कर्दमः। अस्तु पद्य पदशब्दात् यत् प्रत्ययः यत् प्रत्यये पद् यत् पद्य पाद पद पदयत्य पद् पदशब्दः पदम् अस्मिन् दृश्यं पदशब्दः यत् प्रत्ययः अकारलोपः पदुय पद्य इति भवति। मूलमस्याबर्हि इति अग्रिमं सूत्रं मूलम् आबर्हणम् आबर्हः मूलम् अस्य आबर्हि इति त्रिपदं सूत्रम्। आबर्हि इत्युक्ते उत्पाटनम् इत्यर्थः तदस्य अस्ति इति आबर्हि। उत्पाटनं नाम यदा वयं पश्यामः यस्य यदा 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 एवं भवति यदा धान्यादिकं भवति धान्यादिकं भवति यदा मुद्गः वा भवतु चणकः वा भवतु यत्किमपि वा भवतु तद् यदा शुष्कं भवति तस्य मूलमेव तत्र उत्पाटयति खलु तद् सस्यं पुनः तत्र न तिष्ठति तदेव उत्पाटयति उत्पाटयति इति मूलं मूलेन सह यद् निष्कासयति तस्य प्रयोगः उत्पाटनम् इत्युच्यते। उत्पाटयतु इत्युक्ते मूलतः एव निष्कासयतु इत्यर्थः उत्पाटयति। तस्य शब्दः अस्ति आबर्हः इति आबर्हणम् आबर्हः
उत्पाटनम् आपर्घः इत्युक्ते उत्पाटनम् इत्यर्थः यस्य उत्पाटनकार्यं भवति तदस्य अस्ति इति आबर्हि तदस्य अस्ति इति आबर्हि यत्र मूलम् आबर्हि येषां ते मूल्याः मुद्गाः मुद्गः वा भवतु चणकः वा भवतु एते सर्वे मूल्याः मुद्ग मूल्याः भवन्ति मूल्याः इत्युक्ते तेन मूलेन उत्पाटयन्ति यदा ते पक्वं भवति तदा मूलेन उत्पाटयन्ति तत् सस्यम् अन्येषां तथा नास्ति खलु अन्येषां यदा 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 जम् यदा सन्त्रा इत्यादिकं भवति तद् केवलं फलं निष्कासयति वृक्षं न निष्कासयति परन्तु यदा धान्यानां तथा नास्ति तेषां मूलेनैव निष्कासयति पुनः अग्रिमं पुनः भिन्नं करोति तर्हि एवमस्ति पश्यतु मूलम् अस्य अबर्हि तत्र मनोरमायां किमपि अस्ति मूल्यमुद्र पश्यतु आबर्हणं नाम उत्पाटनम् इत्यर्थः उपसर्गवशाद् वृहु उद्यमने इति धातोः उत्पाटने वृत्तिः तत्र कथं शब्दस्य निष्पत्तिः इत्युक्ते आ इति उपसर्गः बृहु उद्यमने बृहु उद्यमने इति धातोः उत्पाटने आ इति उपसर्गेण तत्र अर्थे उत्पाटने वृत्तिः भवति इत्यर्थः एवमस्ति तर्हि सूत्रार्थः स्पष्टः सूत्रार्थः मूल मूलमस्य आबर्हि इति मूलम् मूलशब्दात् इति उपसर्गवशाद् बृह इति धातोः उत्पाटने इत्यर्थः तत्र किं भवति प्रथमान्तात् मूलशब्दात् आबर्हि इत्यर्थे आबर्हि इत्यर्थे यत् स्यात् मूलं प्रथमान्तात् मूलशब्दात् आबर्हि इत्यर्थे यत् स्यात् इति सूत्रार्थः यत् स्यात् इति सूत्रार्थः मूलम् आबर्हि येषां ते मूल्याः मूलम् आबर्हि येषां ते इति मूलम् आबर्हि येषां ते यदा मुद्गाः मुद्गाः मुद्गानां यत्र मूङ् मुद्गानां यदा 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 पक्वं भवति धान्यानि पक्वानि भवन्ति तत्र जड जडेन सह उत्पाटयन्ति मूलेन सह उत्पाटयन्ति तेन कारणेन ते मुद्गाः मूल्याः इति उच्यन्ते ते मुद्गाः मूल्याः इति उच्यन्ते मूल्याः मुद्गाः कारण मूलेन उत्पाटयन्ति इत्यर्थे मूल्याः मुद्गाः मूल्येन उत्पाटयन्ति अहं किं वदामि अहमत्र अद्य अहमत्रैव स्थगयामि मम किञ्चित् एतत् आफ् करोमि।